ॐ नमो भगवते वासुदेवाय सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीकृष्णाय वयं नुमः। अथ श्रीमद्भागवत महात्म्य अथ द्वितीयोऽध्याय। नारद उवाच वृथा खेदयशे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हूतस्तु भगवान् याति नीचग्रहेष्वपि। सत्यादित्रियुगे बोधे वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तिपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा गता भुवि घृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिक्षयं प्राप्ता पाखण्डाभयपीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयिमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षाता कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वापायं चिन्तयाम्यहं। कलिना सदृशः कोऽपि युगो नास्ति वरान्ने तस्मिस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरिर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाभिः पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसितभक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति किं नाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिः साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। क्रीडां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्ण पुरस्थिता। भक्तिद्रोहकरा ये च ते शीदन्ति जगत्त्रये दुर्वासादुगमापन्नः पुरा भक्तविनिन्दिकः। अलम व्रतैरलं तीर्थैरलं योगैरलं मखैः अलम ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य च सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद्विमुञ्चामि ते चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मद्बाधा ध्वंसिताक्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। सूत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधमनानमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य करणान्ते शब्दमुच्चे समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां। वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानो तदा तेन कथञ्चित् चोत्थितौ बलात्। नेत्रैरनवलोकन्तौ जिह्वन्तौ सालसावुहौ भगवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ क्षुत्क्षामौ तौ निरीक्ष्यैव पुनः स्वापरायणौ। ऋषिश्चिन्तापरो जातः किं विधेयं मयीति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवाभून्मारिषे खिद्यतामिति उद्यमः सबलस्तेयं भविष्यति न संशय। एतदर्थं तु सत्कर्म सुरसे त्वं समाचर तत्ते कर्म विधास्यन्ति साधव साधुभूषणाः। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति। इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारद उवाच
अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं युक्तं व्योमभाषया सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वे किंचिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्ज्ञेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावह वेदवेदान्तघोषैश्च गीतापाठैर्विबोद्धं भक्तिज्ञानविरागाणां नोत्तिष्ठत्रिकं यदा उपायो नापरोस्तीति कर्णे कर्णे जपन् जनाः योगिनो नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणैः पृष्टैर्निर्णयोक्तं दुराशदं ततश्चिन्तातुरः सोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चय तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिषत्तमः नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमारा ब्रूतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन संयुक्ता पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः लीलामृतसरोन्मत्ताः कथया कथामात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान्न बाधते येषां भ्रमङ्गमात्रेण द्वारपालो हरिपुराः भौमो निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारा ऊचुः मां चिन्तां कुरुदे वर्षे हर्ष विचित्ते समावह उपाय सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणि सदा श्रीकृष्णदासानाम् अग्रणीर्योगभास्कर त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्ते संस्थापना सदा श्रीभिर्बहवो लोके पन्थाना प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधका पन्थाः सतु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुस्वाद्य स्थिरचित्तः प्रसन्नधिः द्रव्ययज्ञा तपोयज्ञा योगयज्ञा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः तत्कर्मसूचको नूनं ज्ञानयज्ञा स्मृतौ बुधैः श्रीमद्भागवतालापा सतु गीतासुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् वृजिष्यति द्वयो कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वने कलेर्दोषा इमे सर्वे छिन्नशब्दाद्वृका इव ज्ञानवैराग्यसंयुक्ता भक्ति प्रेमरसाभः प्रतिगेहं प्रतिजनं तदा क्रीडां करिष्यति नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैर्प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापत्तत्कथं बोधमिष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयं येन भवन्तो मोघदर्शनाः विलम्बो नाथ कर्तव्यः शरणागतवत्सलाः कुमारा ऊचुः वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृति आमूलाग्रं रसस्तिष्ठन्नास्ते न स्वाद्यते यथा स भूय संपृथग्भूत फले विश्वमनोहर यथा दुग्धे स्थितं सर्पेन्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं सर्गराव्याप्य तिष्ठति पृथग्भूता च सामिष्टा सा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितम् वेदान्तवेदसुस्नाते गीताया अभिकर्तरि परितापवती व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणम्